ॐ श्रीरामरे श्रीगणेशाय नमः अस्य श्रीरामरेक्षास्तोत्रमन्त्रस्य बुद्धकौशिक ऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्चन्तः सीताशक्तिः श्रीमत् हनुमान्कीलकम् श्रीरामचन्द्र प्रीत्यर्तेजवे विनियोगः अध ध्यानम् ध्याये राजानुबाहुम् द्रुदशर धनुषम् बद्धपद्मासनस्तम् पीतम् वासोऽवसानम् नव कमलदल प्रसन्नम् नीरदाबम् नानालङ्कार दीप्तम् ददत रामचन्द्रम् चरितम् रघुनाथस्य शतकोडि प्रविस्तरम् एकैकमक्षरम् पुंसाम् महापातकनाशनम् ध्यात्वा नीलोल्पलश्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् जडामुगुड मण्डितम् सासीतूण धनुर्बाण पाणिम् नक्तम् चरान्दकम् स्वलीलया जगत्रादुम् आविर्भूतमजम् विभुम् राम रक्षाम् पडेत् प्राज्ञः पावत्नीम् सर्व शिरो मे राघव पादु फालम् दशरदात्मचः कौसल्येयो दृशौ विश्वामित्र प्रिय घ्राणम् पादौ मगत्राता मुखम् सौमित्री वल्सलः जिह्वाम् विद्या निी पादु कण्ठम् बरदवन्तितः कन्दौ दिव्यायुधपादौ भुजौ भग्नेश कार्मुगः करौ सीतापदि पादौ हृदयम् जाम्यदज्ञजेत् पार्श्वे रघुवरपादौ कुक्षीक्ष्वाकुनन्तना मध्यम् पादु सी, नाभिम् जाम्बवदाश्रयः सुग्रीवेश कडी पादु सक्थिनी हनुमत् प्रभु ऊरु रघूतमपादु गुह्यम् रक्ष कुलान्धकृत् जानुनी सेतु कृत्पादु जङ्के दश पादौ विभीषण श्रीत पादु रामो वबु एताम् राम बलो रक्षाम्या सुकृती पडेत् सचिरायु सुखी पुत्री विजयी विनयी भवेत् पादाल भूदल व्योम चारिणश्चब्दचारिणः न द्रष्टुमभिषक्तास्ते रक्षिदम् राम नामभि रामेदि राम भद्रेदि रामचन्द्रे राम वा स्मरन् नरो न लिप्यते भुक्तिम् विन्ददि जग जैत्रैकमन्त्रेण राम नाम्नाभिरक्षितम् यकण्ठे धारयत्तस्य करस्ता सर्वसिद्धया यो राम पडेत् अव्याहदाज्ञ सर्वत्र लभते जय मङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि माम् हर तथा लिखितवान् प्राधा प्रबुद्धो बुद्ध कौशिकः रामोदाशर दिशूरो लक्ष्मणानुचरो बली काकुल्स्त पुरुष पूर्ण कौसल्यानन्द वर्धनः वेदान्त वेद्यो यज्ञैष पुराण पुरुषोत्तमः जानकी वल्लभ श्रीमान् पराक्रमः इत्येतानि नित्यम् मद्भक्ता श्रद्धयान्विता अश्वमेधादिगम् पुण्यम् सम्भ्राप्नोदीन संशयः सन्नत्त कवजी खड्गी चाबबाणदरो युवा गच्छन् मनोरथोऽस्माकम् रामपा दुःस लक्ष्मणः तरुणौ रूप सम्पन्नौ सुगुमारौ महाबलौ पुण्डरीक विशालाक्षौ चीरकृष्णजिनाम्बरौ फलमूलाशिनौ दान्तौ ताबसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ दन्यो भद्र निस्त्रिंशौ काक पक्षधरौ श्रुतौ वीरौ माम् पदि तावुभौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षकुर निहन्तारौ त्रायीताम् नो आत सज्जद अनुषा विशु स्पृशावक्षया रक्षणाय मम राम वग्रदा पदी सदैव गच्छताम् आराम कल्प वृक्षाणाम् विराम सकलापदाम् अभिराम त्रिलोकानाम् राम श्रीमान् सन प्रभु रामाय राम भद्राय राम चन्द्राय वेदसे रघुनाथाय नाथाय सीताय पदये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरदाग्रज श्री राम राम श्रीराम रामरण श्री कर्कश राम राम श्रीराम राम शरणम् श्री भव राम राम लोगाभिरामम् रणरङ्गधीरम् राजीवनेत्रम् रघुवंश नादम् कारुण्य रूपम् करुणाकरम् तम् श्रीरामचन्द्रम् शरणम् प्रबध्ये दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्म च पुरतो मारुतिर्यस्य तम् वन्दे रघुनन्तनम् गोष्पतीकृत माशीम् मशकीकृत राक्षसम् रामायण महामालारत्नम् वन्दे अनिलात्मजम् अघौक तिष्ठ दूरे त्वम् रोगास्तिष्टन्तु दूरतः वरीवर्ती सतास्माकम् हृदि रामो धनुर्धरः राम राम तव पाद पङ्कजम् चिन्तयामि मुक्तये वन्दिदम् सुर मौलिभिर्ध्यायिदम् मनसि योगिभिः सता श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्रचरणौ वजसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणम् प्रपद्ये रामम् दुर्वादल श्यामम् पद्माक्षम् पीदवाससम् स्तुवन्दि नामभिर्दिव्ये न ते संसारिणो नरः रामम् लक्ष्मण रघुवरम् सीतापदीं सुन्दरम् कागुल्म् करुणार्णवम् गुणनिधिम् विप्रियम् धार्मिकम् राजेन्द्रम् सत्यसन्दम् दशरथ तनयम् श्यामळम् शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुगुल तिरकम् राघवम् रावणारीम् माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सका रामचन्द्र सर्वस्वम् मे नाम चन्द्रोदयालु नान्यम् जानेनैव जाने न जाने, जाने। मनोजवम् मारुदतुल्यवेगम् जिदेन्द्रियम् बुद्धि मदाम् वरिष्ठम् वादात्मजम् वानर यूथ मुख्यम् श्रीराम दूतम् प्रबध्ये कूजन्दम् राम रामेधि मधुरम् मधुराक्षरम् आरुह्य कविता शाखाम् वन्दे वात्मीकि कोकिलम् आबदामभहर्तारम् दादारम् सर्वसम्पदाम् लोगाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् भजनम् भव बीजानाम् आर्जनम् सुगसम्पदाम् तर्जनम् यमदूतानाम् राम रामेदि गर्जनम् रामो राजमणि सदा विजयते रामम् रमेशम् भजे रामेणाभिहता निशाचर रामाय तस्मै नमः रामन्नास्ति परायणम् परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयम् सदा भवतु मे भो राम मामुद्धरः श्रीराम राम रामेदि रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनामवरानने राम नाम वरानौ न इति एतानि रामनामानि प्रादरुद्दायय पडेत् अपुत्रो लभदे पुत्रम् धनार्ती लभदे धनम् इति श्रीबुद्धकौशिक विरचितम् श्रीरामरक्षास्तोत्रम् सम्पूर्णम्